नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्युति आदौ प्रमुखाः वार्ताः। केरलस्य रेल विकासगतिवेगं वर्धापयितुं केन्द्रसर्वकारः उच्चगति रेल परियोजनाया समग्रे अग्रे गच्छेदिति वदति। परियोजनानुसारम् अधिकतम गतिवेगता 102 किलोमीटर् भवति। स्तम्भनिर्मितीकरणात् पश्चात् भूप्रदेशान् प्रत्यर्पयिष्येत् इति वार्तांशः। परियोजनानुसारं तिरुवनन्तपुरतः कोळिकोड पर्यन्तं प्राप्तुं सार्धहोराद्वयं केवलम् अपेक्षितं भवेदित्यस्ति कल्पना। 15 दिनाभ्यन्तरे औद्योगिक घोषणा। शबरिगिरौ शबरीशस्य सुवर्णचोरी प्रकरणे आचरित संघटित चौरकार्ये न्यायाधीशाय ईडी मुरारी बाबुं त्वरितरीत्या प्रश्नकरणं करिष्येत्। अपराधीनां सम्पत्तिं जप्तं कर्तुमपि निर्देशम् आगतमस्ति। संघटितरीत्या आचरित चौरकार्ये कांग्रेस् पक्षस्यापि सम्बन्धः अस्ति इति वार्तांशः। अस्य भागतया विपक्षीयानां विरुद्धं प्रतिषेधः कर्तुम् आरब्धमस्ति। कोळिकोड युवमोर्चा दलीयानां विरुद्धाचरणे संघर्षम् उद्भूतम्। कालधन शोधन प्रकरण सम्बन्धी न्यायव्यवहारे रोबर्ट् वद्रा दूषकः इति वार्तांशः। एतत् सम्बन्धी इतोपि अधिक प्रामाणिक अंशान् समर्पयितुम् ईडी विभागाय कालपरिधिं दत्त्वा दहलीस्थ रोस् अवेन्यू न्यायालयः दक्षिणदलनेतृणा साकं शस्त्रव्यापारी सञ्जय भण्डारी अपि न्यायपाशे एतदनुपतितः। न्यायव्यवहारसम्बन्धी प्रकरणश्रवणम् अस्य मासस्य 26 दिनाङ्के सम्भवेदित्यस्ति सूचनांशः। जनं दृश्यमाध्यमेन यद् उक्तं तदेव वास्तविकं वृत्तान्तमिति सूचनांशः। पीएम श्री वादविवाद घोषणा शबरीशस्य संघटितं धनलुण्ठनं गोपनं कर्तुमेव सम्प्रवृत्तः इति आरोपः। परियोजनायां निगूढः भूत्वा गुप्तक्रीडाम् अनुवर्तयितुं पिणरायि सर्वकारः मन्त्रिमण्डलस्य प्रतिवेदनम् अवलोकनं कृत्वा समग्रे गमिष्येति शिक्षा विभागः। गणतन्त्र दिनाचरणस्य भागतया अन्तिमसज्जतायां भारतं राष्ट्र राजधान्याम् उच्चसुरक्षा नियोजनं विन्यस्तमस्ति। यूरोपीय समिति अध्यक्ष शीघ्रमेव दिल्लीनगरम् आगमिष्यति। मुक्तव्यापारसम्बन्धी प्रसंविधायां महत्त्वपूर्ण मेलनं भविष्येत्। वार्ताः विस्तरेण। बहुवारं वृश्चिकासनं कृत्वा योग आचरणे रेकॉर्ड संसृज्य 15 वयस्कः एच श्रीहरि मावेलिकर विद्याधिराज विद्यापीठं सेंट्रल एंड सैनिक विद्यालयस्य 10th-वर्ग छात्रः भवति। एच श्रीहरि इंडियन बुक ऑफ रेकॉर्ड इत्यस्य 27-उत्तर-2000-तमवर्षस्य अभिलेखनम् एव अनेन परिवर्तनं प्राप्तम्। 15-उत्तर-2000 मावेलिकर विद्याधिराज विद्यापीठे छात्रः जातः श्रीहरि। विद्यालयस्य अस्य पाठ्यविषयं भवति योगमत्सराय 6ष्टमकक्षा छात्रः वर्तमानकाले चितः इत्यतः योग जीवनस्य अंशो जातः। योगायां श्रीहरिणः विस्मयप्रकटनम् इंडियन बुक्स ऑफ रेकॉर्ड्स एडिटोरियल बोर्ड दृष्ट्वा अभिलेखः अङ्गीकरोत्।